अदिति। नमस्कारः, मम नाम महती। श्री विवेकानंद पंचकम्। अनित्यदृश्येषु विवेच्य नित्यम्, तस्मिन् समादत्त इह स्मरीलय। विवेकवैराग्य विशुद्धचित्तम्, योऽसौ विवेकी तमहं नमामि। विवेकजानन्दनिमग्नचित्तम्, विवेकदानैक विनोदशीलम्, विवेकभासा कमनीयकान्तिम्, विवेकानन्दमहं नमामि। हितं च विज्ञानमधिष्ठयत्येत्, निरन्तरं चारि मध्यान्तहीनं, सुखं सुरूपं प्रकरोति यस्य, आनन्दमूर्तिं तमहं नमामि। सूर्यो यतान्दं तमो निहन्ति, विस्मर्यता दुष्टचराञ्छिनत्ति, तथैव यस्य किल नेत्रलोभं, निरूपं त्रितापं विमुखीकरोति। तं देशिकेन्द्रं परमं पवित्रं, विश्वस्य पारं मधुरं यतीन्द्रं, यत्राय नृणां नरमूर्तिमन्तं, विवेकानन्दमहं नमामि। विवेकानन्दमहं नमामि। धन्यवादः। धन्यवादः। सभा कार्यक्रमः केषुचित् क्षणेषु एव आरप्स्यते। एतस्य अनन्तरं सांस्कृतिककार्यक्रमः भविष्यति। भवन्तः सर्वे अत्रैव तिष्ठन्ति इति प्रतीक्षां कुर्वन्ति अस्मि। सांस्कृतिक ಕಾರ್ಯಕ್ರಮವು ಸಭಾ ಕಾರ್ಯಕ್ರಮದ ನಂತರ ನಡೆಯಲಿದೆ. ಕಡೆಯ ನಂತರವೂ ಕಡೆಯವರೆಗೂ ನೀವೆಲ್ಲರೂ ನಮ್ಮೊಟ್ಟಿಗೆ ಇರ್ತೀರಾ ಅಂತ ನಾನು ಭಾವಿಸ್ತೀನಿ. अतिथि महोदयाः उपरि आगच्छन्तु इति निवेदयामि, प्रार्थयामि।
चंदना भगिनी। साधूनां दर्शनं पुण्यं तीर्थभूता हि साधवः तीर्थं फलति कालेन सद्य संस्कृत संगमः। सर्वेभ्यः शुभ सायंकालः। एतावत्पर्यन्तं प्रचलित सांस्कृतिक कार्यक्रमान् भवन्तः सर्वे आनन्देन दृष्टवन्तः, अपि च संस्कृतभाषायाः अभ्यासं कुर्मः इति दृढसङ्कल्पं कृतवन्तः इति अहं भावयामि। इदानीम् औपचारिककार्यक्रमस्य प्रारम्भः दीपज्वालनेन भविष्यति। दीपं ज्योतिपरब्रह्म दीपं सर्वतमोपहं दीपेन साध्यते सर्वं सन्ध्यादीप नमोस्तुते। आगतान् अतिथिवरेण्यान् सविनयं निवेदयामि यत् दीपप्रज्वालनपूर्वकं संस्कृतसङ्गमकार्यक्रमस्य उद्घाटनं कुर्वन्तु इति। भद्रं कर्णेभिः शृणुयामदेवाः भद्रं पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतंगमय। ॐ शान्तिः शान्तिः शान्तिः। भारतीय संस्कृतेः सारसर्वस्वं निहितमस्ति वेदवाङ्मये। धन्यवादः नरसिंह भट्ट महोदयः, मित्राणि च। इदानीं श्रीमान् राजाराम मूर्ति महोदयं निवेदयामि यत् आगतवतान् अतिथीनां स्वागतं परिचयं च करोतु इति। श्रीमान् राजाराम मूर्ति महोदयः बेङ्गळूरु नगरस्य संस्कृतभारत्याः अध्यक्षः। सर्वेभ्यः नमस्काराः। वेदिकायां विद्यमानानां ज्येष्ठानां परिचयं कारयितुम् अहम् अत्र अस्मि। मुख्य अतिथिरूपेण मञ्चम् अलङ्कृतवान् अस्ति श्रीमान् मोहनदास महोदयः। महोदयस्य परिचयस्य आवश्यकता नास्ति इति अहं मन्ये, तथापि औपचारिकरूपेण अहं किञ्चित् वक्तुम् इच्छामि। मोहनदास पै महोदयः चार्टर्ड् अकौण्टेण्ट् अस्ति। इन्फोसिस् मध्ये 1994 तः 2011 पर्यन्तं कार्यं भिन्न दायित्वानि स्वीकृत्य कार्यं कृतवान् अस्ति। तस्याः संस्थायाः अभिवृद्ध्यर्थं महान्तं योगदानं कृतवान् अस्ति। सद्यः संस्कृत अभिमानी एषः मणिपाल् ग्लोबल् एजुकेशन् मध्ये अध्यक्षः वर्तते। केर्कर् संस्थायां तथा सेक्यूरिटी एक्सचेंज बोर्ड ऑफ इंडिया सेबी टैक्स इन्फॉर्मेशन नेटवर्क एतेषु संस्थेषु सदस्यः च वर्तते।
आदेशे शिक्षण विकासाय बहु कार्यं कुर्वन् अस्ति एषः विशेषतः प्राथमिकशिक्षणे। महोदयः अक्षयपात्र फौण्डेशन् इति संस्थायाः स्थापकेषु अन्यतमः अस्ति। एतं महोदयं संस्कृतभारती पक्षतः हार्दं स्वागतं व्याहरामि। महोदयाय उपायनपूर्वकं गौरवं समर्पयतु इति संस्कृतभारत्याः PRO श्रीमान् श्रीनिवासमहोदयं निवेदयामि। महोदयः शिक्षणायुक्तः कमिश्नर् आफ् पब्लिक् इन्स्ट्रक्शन् 1996 बैच् मध्ये IAS पदवीं प्राप्य कर्नाटक कैडर् मध्ये कार्यं कुर्वन् अस्ति। मूलतः बिहार राज्यप्रदेशः। पट्ना विश्वविद्यालये महोदयस्य अध्ययनम् अभवत्। संस्कृत अभिमानी एषः प्राथमिकशिक्षणमन्त्रिणः प्रतिनिधिरूपेण अत्र कार्यक्रमे उपस्थितः अस्ति। एतं महोदयं संस्कृतभारती पक्षतः हार्दं स्वागतं व्याहरामि। महोदयाय उपायनपूर्वकं गौरवं समर्पयतु इति कर्नाटकराज्य प्रकल्पप्रमुखं श्री सत्यनारायणमहोदयं निवेदयामि। श्रीमान् चम्मुकृष्णशास्त्री महोदयः संस्कृतभारत्याः आरम्भकर्तृषु अन्यतमः। एषः बहूनां ग्रन्थानां लेखकः, कविः, भाषणकारः च अस्ति। एषः बहूनां संस्कृतक्षेत्रे आगमनाय प्रेरणादायकः अस्ति। येषु अहमपि एकः। सरलसंस्कृतमाध्यमेन दशसु दिनेषु संस्कृत अध्ययनं साध्यम् इति निरूपितवन्तः। सद्यः संस्कृतभारत्याः प्रकाशनप्रमुखः भूत्वा देहलीं केन्द्रीकृत्य संस्कृतविकासाय कार्यरतः अस्ति। एतं महोदयं संस्कृतभारती पक्षतः हार्दं स्वागतं व्याहरामि। एतस्मै उपायनपूर्वकं गौरवं करोतु इति अत्र संस्कृतभारत्याः उपमन्त्रीरूपेण कर्नाटकराज्यस्य उपमन्त्री बालमुरलीकृष्णं निवेदयामि। अस्मिन् कार्यक्रमे केचन ज्येष्ठाः उपस्थिताः सन्ति। तेषां परिचयं कारयितुम् इच्छामि। सम्भाषणसन्देशस्य संवादकः श्रीमान् जनार्दन हेगडे महोदयः। सः अपि संस्कृतभारत्याः आरम्भकर्तृषु अन्यतमः। अनन्तरम् अखिलभारतीय संघटनमन्त्री श्रीमान् दिनेश कामत् महोदयः संस्कृतभारत्याः। सः अपि अत्र उपस्थितः अस्ति इति अस्माकं महान् सन्तोषः। अत्र आगतेभ्यः सर्वेभ्यः स्वागतं वाह्य विरमामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः राजाराममूर्ति महोदय। अधुना सुहास महोदयः इतिवृत्तं श्रावयति। एषः सुहास महोदयः बेङ्गळूरुनगरस्य इंडियन इंस्टिट्यूट ऑफ साइंस मध्ये इलेक्ट्रॉनिक्स विभागस्य छात्रः, संस्कृताभिलाषी,
संस्कृतभारत्याः मलेश्वरं विभागस्य कार्यकर्ता च सुहास महोदयः। । 1982 तमे वर्षे त्रयाणां तरुणानां मनसि एवम् एका चिन्ता आगता। वयं संस्कृतपत्रिकाम् एकाम् आरक्ष्यामः इति। तदा कश्चित् ज्येष्ठः एवम् अवदत्, तत्तु सम्यक् अस्ति, किन्तु पठितारः कुत्र सन्ति इति, वेर् आर् द रीडर्स् फार् संस्कृतपत्रिका इति। तदा ते चिन्तितवन्तः, सत्यं भोः, एतत् प्रथमं वयं संस्कृतसम्भाषणकर्तॄणां निर्माणं कुर्मः इति। तदा ते अत्रैव बेङ्गळूरुनगरे एव, जयनगरे एव प्रथमसंस्कृतशिबिरम् आरम्भं कृतवन्तः। प्रथम संस्कृत स्पोकन् संस्कृत वर्क्शाप् 10 दिनात्मकं, लर्न् संस्कृत इन् 10 days इति। इदानीम् आफ्टर् 32 years we have come a full circle। इदानीम् अत्र वयं स्मः। In 32 years संस्कृतभारत्या न 1000 न 2000 किन्तु 80,000 शिबिराणि चालितानि सन्ति। तादृशः अस्ति संस्कृतप्रभावः भारते इदानीम्। यं बीजं ते तदा स्थापितवन्तः, सः बीजः इदानीं संस्कृतभारती महावृक्षः विराजते। तस्य वृक्षस्य अधच्छायायां सहस्रशः जनाः प्रतिवर्षं संस्कृतं पठन्ति च पोषयन्ति अपि। तस्य वृक्षस्य शाखाः न केवलं भारते किन्तु 14 देशेषु प्रसृताः सन्ति। तादृशः अस्ति संस्कृतशक्तिः जगति इदानीं। ते तरुणाः आसन् किल, तेषु इदानीम् अन्यतमः अस्ति, इदानीमेव वेदिकायां श्रीकृष्णशास्त्री महोदयः इति। अस्य कार्यक्रमस्य सौभाग्यमस्ति। गतमासद्वये संस्कृतभारत्या बेङ्गळूरुनगरे 60 शिबिराणि चालितानि सन्ति। तत्र प्रसिद्धदेवालयेषु इन्फोसिस्, ओराकल् तथा ऑन्जे, टेक्सास् इन्स्ट्रुमेण्ट्स् इत्यादि संस्थासु तथापि IISc इत्यादि शैक्षणिक विद्यालयेषु सर्वत्र शिबिराः चालिताः। तथापि तेषाम् उत्साहं दृष्ट्वा अक्षरे एकः कुटुम्बवर्गः अपि कृतः, फैमिली वर्कशॉप दिनत्रयात्मकं, यत्र समस्तपरिवारः एव आगत्य संस्कृतवातावरणे दिनत्रयम् अजीवत्। तथा मासद्वये संस्कृतभारत्या बहूनि कार्यक्रमाणि कृतानि सन्ति। संस्कृतसङ्गमः एतेषां सर्वेषां कार्यक्रमाणामपि समारोपः अस्ति। अस्य कार्यक्रमस्य अन्या अपि एका विशेषता अस्ति। सा किम् इत्युक्ते, प्रथमवारम् अस्य कार्यक्रमस्य प्रचारः बृहत्रीत्या अन्तर्जालमाध्यमेन कृतमस्ति। यत् आङ्ग्लभाषायां सोशल मीडिया बज़् इति वदन्ति किल, प्रथमवारं कृतमस्ति। ट्विटर मध्ये वा अथवा फेसबुक मध्ये वा अथवा गूगल हैंगआउट्स मध्ये वा सर्वत्र संस्कृतमेव श्रूयते स्म। भवन्तः सर्वेपि प्रायः तत् दृष्टवन्तः। एतादृशं प्रथमवारं कृतमस्ति। तथापि अत्रतः यत् कैमरा अस्ति ततः यः कोऽपि कुत्रापि जगति, स्पेन् मध्ये वा, जपान् मध्ये वा, अमेरिका मध्ये वा संस्कृतानुरागी अस्य कार्यक्रमस्य प्रतिनिमिषमपि द्रष्टुं शक्नोति। सा आयोजना अपि कृता अस्ति। एतेन लिटरली संस्कृतस्य गर्जनं यत् अस्ति तत् लिटरली इदानीं नक्षत्रपर्यन्तं श्रूयते सैटेलैट् द्वारा। संस्कृतं तु प्राचीना भाषा वर्तते, किन्तु आधुनिकजगति अपि तस्य पात्रं महत्तरं वर्तते इति वक्तुम् अस्माकम् आशा आसीत्।
इदानीम् अद्य प्रारभ्य वयम् ई-लर्निंग, ऑनलाइन कोर्सवेयर, ऑनलाइन वीडियोस इत्यादि माध्यम उपयोगेन अपि संस्कृतं प्रसारणं कुर्मः इति वयं निश्चितवन्तः। भवन्तः सर्वे इदानीम् अत्र आगत्य संस्कृतकुटुम्बं प्रविष्टवन्तः सन्ति। भवतां सर्वेषामपि अहं स्वागतं करोमि। तथापि भवन्तः सर्वे अस्माकं संस्कृतस्य च पोषणं कुर्वन्ति इति अहं निरीक्षां करोमि। धन्यवादः। धन्यवाद सुहास महोदय। अतिथि महोदयं श्रीमन्तं मोहम्मद मोहसिन महोदयं सभाम् उद्दिश्य कानिचन हितवचनानि वदतु इति प्रार्थयामि। संस्कृत संगम मुख्य अतिथि ಆಗಿರುವ ಸನ್ಮಾನ್ಯ ಶ್ರೀ ಮೋಹನ್ ದಾಸ್ ಪೈ ಅವರೇ, ಶ್ರೀಮಾನ್ ರಾಜಾರಾಮ್ ಅವರೇ, ಶ್ರೀಮಾನ್ ಶಾಸ್ತ್ರಿ ಅವರೇ ಮತ್ತು ಇಲ್ಲಿ ಬಂದಿರುವ ಎಲ್ಲ ಆಹ್ವಾನಿತರೆ, ಬಂಧುಗಳೇ, ಅಕ್ಕ ತಂಗಿಯರೇ, ತಾಯಂದಿರೇ ಮತ್ತು ಮುದ್ದು ಮಕ್ಕಳೇ, ನಾನು ಇವತ್ತು ಆಸ್ ಎ ರಿಪ್ಲೇಸ್ಮೆಂಟ್ ಗೆಸ್ಟ್ ನಾವು ಇಲ್ಲಿ ಬಂದಿದ್ದೀವಿ. ಯಾಕಂದರೆ ಈ ಪ್ರೋಗ್ರಾಮ್ಗೆ ಸನ್ಮಾನ್ಯ ಸಚಿವರಾದ ಶ್ರೀ ಕಿಮ್ಮನೆ ರತ್ನಾಕರ್ ಅವರು ಬರಬೇಕಾಗಿತ್ತು. ಬಟ್ ಕೆಲವು ಅನಿವಾರ್ಯ ಕಾರಣಕ್ಕೆ ಅವರು ಬಂದಿಲ್ಲ. ಆದ ಕಾರಣ ನಾವು ಅವ್ರ ಪರವಾಗಿ ಇಲ್ಲಿ ತಮ್ಮ ಸಮ್ಮುಖದಲ್ಲಿ ನಾವು ಬಂದಿದ್ದೀನಿ. ಮತ್ತು ಸನ್ಮಾನ್ಯ ಸಚಿವರು ಈ ಪ್ರೋಗ್ರಾಮ್ಗೆ ವಿಶ್ ಆಲ್ ದ ಬೆಸ್ಟ್. ಎಲ್ಲ ತರಹದ ಯಾವ ಸಂಸ್ಕೃತ ಸಂಗಮ್ ಯಾವ ದೇಶಕ್ಕೆ ಆಯೋಜಿಸಲಾಗಿದೆ ಅವರಿಗೆ ಆಲ್ ದ ಬೆಸ್ಟ್ ಆ್ಯಂಡ್ ಆಲ್ ದ ಸಕ್ಸಸ್ ಬರಲಿ ಅಷ್ಟು ಅವರು ತಮಗೆ ವಿಶ್ ಮಾಡಿಗೆ ನಮಗೆ ಕಳಿಸಿದಂತೆ. ಈ ನಿಟ್ಟಿನಲ್ಲಿ ಬಹಳ ನಮಗೆ ಸಂತೋಷ ಆಗಿದೆ. ಮತ್ತು ವಿಶೇಷವಾಗಿ ನಮಗೆ ಇಲ್ಲಿ ಬಂದು ತಮ್ಮ ಸಮ್ಮುಖದಲ್ಲಿ ಮಾತಾಡಲಿಕ್ಕೆ ಬಹಳ ಸಂತೋಷ. ಯಾಕಂದರೆ ನಮ್ಮ ಹುಟ್ಟಿದ ಊರು ಪಾಟಲಿಪುತ್ರ ಆ್ಯಂಡ್ ಪಾಟಲಿಪುತ್ರದಲ್ಲಿ ಸಂಸ್ಕೃತ ಏನು ಕೊಡುಗೆ ಇದೆ ನಮ್ಮಿಂದ ಇಂಗ್ಲೀಷ್ನಲ್ಲಿ ಇದೆ. ನಮಗೆ ಬಹಳ ಸಂತೋಷ ಆಗ್ತದೆ. ಪಾಟಲಿಪುತ್ರದಿಂದ ಬಂದು ಬ್ಯಾಂಗ್ಳೂರಿಗೆ ಸಂಗೀತ ಸಂಗಮಕ್ಕೆ ನಾವು ಭಾಗವಹಿಸಲಿಕ್ಕೆ ನಮಗೆ ಬಹಳ ತಮ್ಮೆಲ್ಲರಿಗೆ ನಾವು ಚಿರಣಿ ಆಗಿದ್ದೀನಿ. ಮತ್ತು ಐ ವಿಶ್ ಆಲ್ ದ ಬೆಸ್ಟ್ ದಿಸ್ ಪ್ರೋಗ್ರಾಮ್. ಮತ್ತು ಕೆಲವು ಅನಿವಾರ್ಯ ನಾವು ಕೂಡ ಸ್ವಲ್ಪ ನಮಗೆ ಈಗ 7 ಗಂಟೆಗೆ ಒಂದು ಫ್ಲೈಟ್ ಇದೆ. ಆ ಕಡೆಯಿಂದ ನಾವು ಈ ಪ್ರೋಗ್ರಾಮ್ ಮುಗಿಸ್ಕೊಂಡು ನಾವು ಡೈರೆಕ್ಟ್ ಏರ್ಪೋರ್ಟಿಗೆ ಹೋಗ್ಬೇಕಂತ ಅಷ್ಟೇ ನಮ್ಗೆ ಸಮಸ್ಯೆ ಇದೆ. ಇನ್ನೂ ಹೆಚ್ಚಾಗಿ ತಮ್ಮ ಜೊತೆಯಲ್ಲಿ ಇದು ಸಂಗೀತ ಸಂಗಮದ ಏನು ಪ್ರಸಾದನ ಮಾಡಬೇಕಾಗಿತ್ತು. ಬಟ್ ಅನಿವಾರ್ಯ ಕಾರಣ ನಮಗೆ ಕೂಡ ಇದು ಅವಕಾಶ ಇಲ್ಲ. ಆದರೂ ಕೂಡ ತಮ್ಮೆಲ್ಲರಿಗೆ ಮತ್ತು ಇವತ್ತಿನ ಎಲ್ಲ ಆಯೋಜಕರಿಗೆ ಮತ್ತು ತಮ್ಮರಿಗೆ ನಾವು ಶುಭಾಶಯ ಕೋರ್ತಾ ನಾವು ವೇಟ್ ಮಾಡಿ ಮುಗಿಸ್ತೀನಿ. ಜೈ ಹಿಂದ್, ಜೈ ಕರ್ನಾಟಕ. श्रीमती पर्वतवर्धिनी भगिनी संस्कृत भारत्याः जयनगर शाखायाः शिबिर संयोजिका। एषा इदानीं वैयक्तिक सुमधुर गीतमेकं गायति। श्रीमती पर्वतवर्धिनी भगिनी। भारत माता बुध जन गीता निर्मल गंगा जलपूता शिरसि विराजित हिमगिरिमुकुटं चरणे हिन्दु महोदधि सलिलं जगमे सस्यलता तरुवसनं जय भारत जननी जय भारत जननी जय भारत जननी जय भारत जननी ऋषिवर घोषित मंत्र पुलकिता कविवर गुंपित पावन चरिता ऋषिवर घोषित मंत्र पुलकिता
मनसि सदा तव पदयुगलं संस्कृत संस्कृति सतत चिन्तनं मम मनसि सदा तव पदयुगलं संस्कृत संस्कृति सतत चिन्तनं भावरागलय ताळमेलनं भावरागलय ताळमेलनं जय भारत जननी जय भारत जननी जय भारत जननी जय भारत जननी भारत माता बुध जनगीता निर्मल गंगा जलपूता शिरसि विराजित हिमगिरिमुकुटं चरणे हिन्दुमहोदधि सलिलं जघने सस्य लतातरुहसनं जय भारत जननी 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 धन्यवादः श्रीमती पर्वतवर्धिनी भगिनी। इदानीं प्रास्ताविकभाषणं करोतु इति श्रीमान् चमूकृष्णशास्त्री महोदयं निवेदनं कर्तुम् इच्छामि। प्रसिद्ध अर्थशास्त्रज्ञः मानवशास्त्रज्ञः शिक्षणवेत्ता मान्य डॉक्टर मोहनदास पै महोदय, संस्कृतभारत्याः बेंगळूरु अध्यक्षः राजाराम महोदय, सभायाम् उपस्थिताः सर्वे संस्कृतभारती ज्येष्ठाः मातरः भ्रातरः अपि च नवभारत निर्मातारः संस्कृतछात्राः अन्ये छात्राश्च युवानः। इदानीं समग्रे भारतदेशे श्रावण पूर्णिमा संदर्भे संस्कृत सप्ताहस्य आचरणं प्रचलति। पूर्वं संस्कृत दिनम् इति आचरणम् आसीत्। 1964 मध्ये संस्कृत दिवसस्य उद्घोषणा अभवत् केन्द्र सर्वकारद्वारा। तदनन्तरं 2000 वर्षे यदा समग्र भारतदेशे संस्कृत वर्ष आचरणं जातं तदा केन्द्र सर्वकारद्वारा संस्कृत सप्ताहस्य घोषणा अभवत्। एवं प्रथमं एकदिनं संस्कृत दिनम् आसीत्। इदानीम् अनन्तरं 7 दिनानि संस्कृत सप्ताहः इति अभवत्। एतदेकं साङ्केतिकम्। एतत् साङ्केतिकं 7 दिनानां संस्कृत दिवस सप्ताहस्य अयं कार्यक्रमः अस्माकं सर्वेषां प्रयत्नेन वर्षस्य 250 सप्ताहाः अपि संस्कृत सप्ताहः भवेयुः। वर्षस्य 365 दिनानि अपि संस्कृत दिनानि भवेयुः अस्माकं सर्वेषां प्रयत्नेन। आसीत् प्राचीनकाले संस्कृत भाषा भारतस्य दैनन्दिन व्यवहारस्य भाषा आसीत्। केवलं शिक्षितजनानां भाषा न, सर्वेषां भाषा आसीत्। कर्मकराणां भाषा आसीत्, मन्त्रिणां भाषा आसीत्, राजमहाराजानां भाषा आसीत्। शिक्षणस्य माध्यमरूपेण संस्कृत भाषा आसीत्। प्रसिद्ध गान्धीवादी इतिहासज्ञः धर्मपाल महोदयः, डॉक्टर धर्मपाल महोदयः एकं पुस्तकं लिखितवान्, द ब्यूटिफुल ट्री इति पुस्तकं। 18th सेञ्चुरी पर्यन्तम्
अथवा 18th सेञ्चुरी मध्ये भारते शिक्षणव्यवस्था कथम् आसीत् इति तस्य वर्णनं करोति। समग्र भारतदेशे विद्यालयाः प्रति जिल्ला कति विद्यालयाः आसन् इति सः ब्रिटिश गजेटियर्स उल्लेखेन स्टैटिस्टिक्स ददाति। संपूर्ण भारतदेशे 1,82,000 विद्यालयाः आसन्। तेषु विद्यालयेषु समग्र भारतदेशे शिक्षण पाठ्यक्रमाः के आसन्? संस्कृत पुस्तकानि आसन्, सेक्युलर एजुकेशन आसीत्, शिल्पशास्त्र शिक्षणम् आसीत्, वैद्यकीय शिक्षणम् आसीत्, गणित शिक्षणम् आसीत्, रसायनशास्त्र शिक्षणम् आसीत्, संगीत शिक्षणम् आसीत्, इतिहास शिक्षणम् आसीत्, सर्वविध शिक्षण व्यवस्था आसीत् संस्कृत भाषा माध्यमेन। अन्य भाषा माध्यमेन न, संस्कृत भाषा माध्यमेन आसीत् शिक्षणं। प्रमाणं किम्? 18th सेञ्चुरी पर्यन्तं भारते शिक्षणं संस्कृत माध्यमेन आसीत् इत्यस्य प्रमाणं किम्? इदानीं यत् प्राचीन मैन्युस्क्रिप्ट्स् लभ्यन्ते 45 lakh manuscripts सन्ति। There are 4,800 collections, 45 lakh manuscripts organized sector मध्ये अस्ति। 5 lakh manuscripts भारतात् बहिः विदेशेषु अस्ति। पुनः भारते ग्रामेषु इदानीमपि 50 lakh manuscripts सन्ति। एतेषु manuscripts मध्ये एक मैन्युस्क्रिप्ट मध्ये अपि संस्कृत ग्रन्थस्य भारतीय भाषा अनुवादः नास्ति। संस्कृतस्य संस्कृत व्याख्यानम् अस्ति, ट्रांसलेशन नास्ति, बिकॉज ट्रांसलेशन तदा न आसीत्। ब्रिटिश आगमन अनन्तरं संस्कृत ग्रन्थानां ट्रांसलेशन अभवत्। तर्हि 18th सेञ्चुरी पर्यन्तं संस्कृतं संस्कृत माध्यमेन पाठ्यते स्म। परन्तु मित्राणि, भारतदेशः कदापि मोनोलिंग्वल देशः न आसीत्। संस्कृत भाषा एका एव न आसीत्, बह्व्यः भाषाः आसन्। ताभिः बह्वीभिः भाषाभिः सह संस्कृत भाषा अपि आसीत्। संस्कृत भाषा एव आसीत् इति न, संस्कृत भाषा अपि आसीत्। एतदेतस्य वैशिष्ट्यं। परन्तु सा संस्कृत भाषा कथम् आसीत्? सर्वभारतीय भाषाणां पूरकरूपेण आसीत्। एतदेव संस्कृतस्य वैशिष्ट्यम्। अद्य भारतदेशस्य यत् चरित्रमस्ति, भारतदेशस्य या आत्मा अस्ति, भारतदेशस्य यत् कैरेक्टर अस्ति, भारतदेशस्य सत्त्वमस्ति, तत् किमर्थमस्ति? तत् संस्कृतकारणेन अस्ति। भारतदेशे अद्य यत् सर्वसमावेशक तत्त्वमस्ति, ऑल इन्क्लूसिव कल्चर, इन्क्लूसिव कल्चर किमर्थमस्ति? संस्कृत कारणेन। आनो भद्राहयन्तु कृतो विश्वतः, सर्वदेव नमस्कारः केशवं प्रति गच्छति इत्यादि इत्यादि एकं सत् विप्राः बहुधा वदन्ति। एतादृशं भारतीय चिन्तनं, सर्वसमावेशक चिन्तनं संस्कृतेन दत्तम्। तत्र सर्वधर्म समभावः इति यत् कथ्यते, सर्वपन्थ समभावः इति यत् कथ्यते, सा समभाव संस्कृतेन प्रदत्तं। सर्वदेव नमस्कारः केशवं प्रति गच्छति। भारतस्य सहना इति वदतु, टॉलरेंस इति वदतु, संस्कृतेन दत्तम्। आदिकालतः अद्यपर्यन्तं भारतस्य चिन्तन प्रवाहः संस्कृत भाषा माध्यमेन दत्तम्। तर्हि भारतस्य इदानीन्तन यत् अस्मिता अस्ति, चरित्रमस्ति, तस्य व्यक्तित्वमस्ति, तत् संस्कृत भाषा द्वारा दत्तम्। अत्र मञ्चे त्रयः सन्ति, राजारामः, मोहनदासः, कृष्णशास्त्री। राजाराम इति नाम संस्कृत नाम, मोहनदास इति नाम संस्कृत नाम, कृष्णशास्त्री इति संस्कृतं। संस्कृतं निष्कासयेत्। पार्श्वे राजाराम इत्यतः, राजाराम इति शब्दः संस्कृत शब्दः, डिसंस्कृतैस् करोतु, राजाराम गच्छति। तदा तस्य आइडेंटिटी एव समाप्तं। मोहनदास इति शब्दं निष्कासयति, तस्य आइडेंटिटी समाप्तं। कृष्णशास्त्री इति डिसंस्कृतैस् करोतु, संस्कृतं निष्कासयति, जस्ट रिमूव इट, मम आइडेंटिटी समाप्तं।
एतदेव संस्कृतस्य प्रासंगिकता वर्तमानकाले यदि संस्कृतं निष्कासयति पुनः मम चरित्रं नास्ति, मम अस्मिता नास्ति, मम चित्रं नास्ति। तर्हि एषा संस्कृतभाषा, संस्कृतभाषायां यत् दर्शनमस्ति, चिन्तनमस्ति, विचारः अस्ति, अद्यतनं न, अहं प्राचीनविषये न वदामि, अद्यतनविषये अपि न वदामि, भविष्यत्कालविषये वदामि। संस्कृत भारत्याः एतत् संस्कृत संभाषण आन्दोलनस्य लक्ष्यं किम्, उद्देशः कः, किमर्थं संस्कृत व्यवहारः, किमर्थं संस्कृत पठनम्? अत्र ये बालाः उपविष्टाः सन्ति, एते बालाः सन्ति, एतेषां प्रैम् टैम्, जीवने एक प्रैम् टैम् भवति, सामान्यतः 25-30 वयसः आरभ्य 50-55 पर्यन्तं जीवने प्रैम् टैम् भवति। यत्किमपि क्रियेटिव् कांट्रिब्यूशन तस्मिन् काले भवति। तर्हि यदा एते इदानीं टीनेजर्स् सन्ति, 10, 15, 18 वयसः बालाः अत्र सन्ति, एतेषां प्रैम् टैम् आगच्छति another 15-20 years अनन्तरम्। अर्थात् इस्वी स्वीकरोति चेत् 2030 आरभ्य 2050-2060 पर्यन्तम् एतेषां सर्वेषां प्रैम् टैम् आगच्छति। तस्मिन् समये विश्वं कथं स्यात् इति चिन्तयतु। 2030 आरभ्य 2050-2060 पर्यन्तं विश्व जागतिक स्थितिः कथं स्यात्, तदर्थं तदा विश्वस्य मार्गदर्शनं करणीयम् एतैः बालैः। एतदेव संस्कृतभारती लक्ष्यम्, एतदेव संस्कृत संभाषण आन्दोलनस्य परिणामः भवेत्। कथं, केन आधारेण? प्राचीन ज्ञानम् आधुनिक ज्ञानं द्वयोः आधारेण भविष्य निर्माणं। पाश्चात्य पूर्वात्य संगमः, पौर्वात्य संगमः, प्राचीन अर्वाचीन संगमः, एतेन ज्ञान बलेन एते अस्माकं अग्रिम परंपरा जनाः, नेक्स्ट जनरेशन इति यत् वदामः, अग्रिम परंपरा जनाः विश्वस्य मार्गदर्शनं कुर्युः। केन आधारेण? भारत आधारेण। भारतम् इत्युक्ते किं? भा इत्युक्ते प्रकाशः, ज्ञानं, रथ मुळुगिद इमर्स्ड, भायां रथः भारतः, प्रकाशे ज्ञाने रथः, व्यक्ति अथवा समाज, पर्सन और सोसाइटी इमर्स्ड इन नॉलेज भारतम्। तर्हि तत् भारतम् ज्ञाने रथत्वम्। अद्य वयं सर्वत्र चर्चां कुर्मः, नॉलेज इंडस्ट्री, नॉलेज इकोनॉमी, नॉलेज सोसाइटी, नॉलेज टेक्नोलॉजी, नॉलेज ड्रिवन ग्लोब। एतत् नॉलेज ड्रिवन ज्ञान नियंत्रित युगे अस्माकं भारतीय बालाः संस्कृत वाङ्मये यत् ज्ञानमस्ति तत् ज्ञानं प्राप्य स्व शाखा ज्ञान शाखा बलं ज्ञान बलम् इतोपि अधिकं कृत्वा विश्वस्य मार्गदर्शनं कुर्युः। तादृश काल निर्माणं करणीयम् अस्माभिः संस्कृत भाषा माध्यमेन। संस्कृत भाषायाः एतादृशं महत्त्वम् अस्ति यत् व्यक्तेः आंतरिक विकासं करोति, आध्यात्मिक विकासं करोति, बौद्धिक विकासं करोति, सर्वतोमुख विकासं करोति। संस्कृत भाषा द्वारा वयं न केवलं ज्ञान प्रचारं कर्तुम् इच्छामः, न केवलं जाति भेदेन विना, मत भेदेन विना, पंथ भेदेन विना, उच्च नीच भेदेन विना, किमपि डिस्क्रिमिनेशन विना सर्वेषां संस्कृत शिक्षणं कुर्मः। संस्कृत द्वारा वयं सामरस्य सम्पादनं कुर्मः। एतदेव अपि समाजे अद्य सामरस्य निर्माणस्य आवश्यकता अस्ति। सर्वविध भेद भावनानां निवारणं कृत्वा राष्ट्रीय भावैक्य निर्माणं संस्कृत संभाषण आन्दोलनस्य उद्देश्यमस्ति। तदपि कार्यम् अस्माभिः संस्कृत भाषा द्वारा करणीयमस्ति। अन्यच्च स्वामी विवेकानन्दस्य सार्धशतवर्ष आचरणं प्रचलति। वयं स्वामी विवेकानन्दस्य जीवनस्य
घटनाः जानीयामः। स्वामी विवेकानन्दस्य जीवनस्य अन्तिमदिने सः किं कृतवान्? स्वामी विवेकानन्दः तस्य जीवनस्य अन्तिमदिने मध्याह्नानन्तरं सायङ्काले स्वशिष्यान् आहूय, विशेषतया विदेशतः आगतान् शिष्यान् आहूय संस्कृत व्याकरण पाठं कृतवान्। लास्ट डे, लास्ट इवनिंग, द लास्ट वर्क ही डिड, लघु सिद्धांत कौमुदी पाठं कृतवान्। लघु सिद्धांत कौमुदी पाठानन्तरं किञ्चित् व्यायामार्थं वाकिंग कृते गतवान्। आगत्य ध्यानार्थम् उपविष्टवान्, तत्रैव समाधिं प्राप्तवान्। स्वामी विवेकानन्दस्य जीवनस्य अन्तिमकार्यं संस्कृत व्याकरण पाठः। तदेव कार्यं यदि स्वामी विवेकानन्दाय अस्माभिः यदि किञ्चित् श्रद्धाञ्जलि दातव्या, तस्य जीवनतः प्रेरणा प्राप्तव्या, तर्हि का प्रेरणा? सर्वे अपि वयं संस्कृत पाठं कुर्मः, व्याकरण पाठं कुर्मः, काव्य पाठं कुर्मः, भाषा पाठनं कुर्मः। परन्तु पाठनं करणीयं चेत् मम संस्कृत ज्ञानम् आवश्यकं, तदर्थम् अहं संस्कृतं पठामि। तर्हि किं करणीयं? लर्न संस्कृत टू टीच संस्कृत। संस्कृतं पाठयितुं संस्कृतं पठ्यताम्। एतद् अस्माकं ध्येयवाक्यं भवेत् अग्रिम केषाञ्चित् वर्षाणां कृते। एकैक कार्यकर्ता चिन्तयेत् संस्कृतं पाठयितुं संस्कृतं पठ्यताम् इति। तथैव अद्य न केवलं भारतदेशे, विश्वे अपि अन्यान्य देशेषु अन्यान्यविध कार्याणि प्रचलन्ति संस्कृत सम्बद्धानि। सिडनी मध्ये एकः विद्यालयः अस्ति, ऑस्ट्रेलिया देशे सिडनी नगरे। तत्र प्रथमकक्ष्यातः संस्कृतं पाठयन्ति। इंटरनेट गत्वा भवन्तः तत्र पश्यन्ति चेदपि वार्ता ज्ञायते। तत्र प्राचार्यः वदति, किमर्थं संस्कृतं पाठयामि इत्यत्र प्राचार्यः वदति, विद्यालय छात्राणामपि यत् स्पीच डिसेबिलिटी येषां बालानाम् अस्ति, तेषां संस्कृत पाठनं करोति चेत् उच्चारणं स्पष्टं भवति, स्पीच डिसेबिलिटी अपि समाप्ता। तदर्थं ते प्रयोगं कृतवन्तः। प्रयोग आधारेण तत् यशस्वी इति ज्ञात्वा इदानीं तत्र संस्कृतपाठस्य आरम्भं कृतवन्तः। एकम् उदाहरणं ददामि, पौर्वात्य उदाहरणं, पाश्चात्य उदाहरणं वदामि। अमेरिका मध्ये कैलिफोर्निया राज्ये नोवा इति बहुशः कौण्टी नाम, तत्र जनवरी 12 प्रतिवर्षं संस्कृत दिवसः इति तैः घोषितः। तत्र कौण्टी द्वारा, कौण्टी नाम जिल्ला इति चिन्तयतु, जिल्ला परिषदा घोषणा कृता जनवरी 12 प्रतिवर्षं विवेकानन्द जन्मदिनं संस्कृत दिवसः इति। इदमिदानीं मॉरिशस मध्ये, मॉरिशस पार्लिमेंट मध्ये स्पोकन संस्कृत बिल इति एकं बिल मण्डनम् अभवत्। देशेन सर्वत्र स्पोकन संस्कृत पाठः करणीयः इति। अहं द्वित्राणि उदाहरणानि उक्तवान्। बहिः विश्वे अन्यान्य देशेषु कथं एतत् प्रचलति इति बहूनि उदाहरणानि सन्ति। भारते अपि अद्य बहुत्र एवं संस्कृतस्य प्रचाराय कार्यकर्तारः प्रयत्नशीलाः सन्ति। कतिचन कठिन विषयाः अपि सन्ति, चैलेंजिंग विषयाः अपि सन्ति। अस्माभिः तदर्थं किं करणीयम् इति चिन्तनीयं च। उदाहरणार्थं शिक्षण क्षेत्रे सेकेंडरी स्कूल एजुकेशन, हायर एजुकेशन, ट्रेडिशनल पाठशालास इति संस्कृत, as far as संस्कृत is concerned, त्रीणि स्थानानि सन्ति। स्कूल एजुकेशन, हायर एजुकेशन, पारंपरिक शिक्षा इति पाठशाला। पारंपरिक शिक्षायां 14 संस्कृत यूनिवर्सिटीज, 5000 संस्कृत पाठशालास, 1000 वेद पाठशालास आगच्छन्ति, and 8 संस्कृत academies also, 7 संस्कृत secondary education boards। एतत् सर्वं पारंपरिक शिक्षणे।
School education, higher education मध्ये 120 general universities have Sanskrit PG departments, 800 Sanskrit PG colleges सन्ति. School education मध्ये 3 national boards सन्ति, CBSE, ICSE, NIOS, 32 state secondary education boards सन्ति. इदानीं स्टेट सेकेंडरी एजुकेशन बोर्ड्स मध्ये सर्वत्र समग्र भारतदेशे 9th 10th मध्ये 3 लैंग्वेज फार्मुला अस्ति, 3 नेशनल बोर्ड्स मध्ये 2 लैंग्वेज फार्मुला अस्ति. +2 मध्ये इतोपि महत्तरं पश्यतु, +2 मध्ये 11th 12th मध्ये ऑल स्टेट बोर्ड्स मध्ये 2 लैंग्वेज अस्ति, 3 नेशनल बोर्ड्स मध्ये 1 लैंग्वेज अस्ति. इदानीं तस्य परिणामः कः? देहली विश्वविद्यालये 42 देहली नगरे 42 कॉलेजेस मध्ये संस्कृत बीए संस्कृत बीए पाठन व्यवस्था आसीत्. संस्कृत बीए इति 42 कॉलेजेस मध्ये इदानीं 22 कॉलेजेस प्रति न्यूनम् अभवत्. केवलं तावत् न, एतस्मिन् वर्षे बीए इत्यत्र संपूर्ण दिल्ली नगरे हिंदी बीए संस्कृत बीए मध्ये देहली प्रांत छात्राः न सन्ति, अन्य प्रान्ततः आगत केचन सन्ति. कारणं किं? दिल्ली नगरे दिल्ली राज्ये एकस्मिन्नपि हायर सेकेंडरी मध्ये 11th 12th मध्ये संस्कृत पाठः न भवति, हिंदी पाठः न भवति. छात्राः न पठन्ति, अतः कॉलेज मध्ये अपि न पठन्ति. इदानीं चिन्तनं करोतु, दिल्ली मध्ये एतेन कारणेन पॉलिसी एजुकेशन पॉलिसी कारणेन गतं. तर्हि एतदेव एजुकेशन पॉलिसी इदानीं स्टेट्स मध्ये आगच्छति इति चिन्तयतु. यतः स्टेट्स चिन्तयन्ति एतद् अनफेयर कॉम्पिटिशन, सेंट्रल बोर्ड मध्ये 2 लैंग्वेज 1 लैंग्वेज अस्माकं 2 लैंग्वेज, तत्र 10th मध्ये 3 लैंग्वेज अस्माकं 2 लैंग्वेज, अस्माकं छात्राणाम् अन्यायं भवति. वयमपि तथा कुर्मः. तदा 10th मध्ये केवलं कर्णाटके कन्नड भवति, इंग्लिश भवति, न हिंदी न संस्कृत न तेलुगु न अन्य कापि. तेलुगु मातृभाषी जनानां कृते 8% पॉपुलेशन कर्णाटक तेलुगु मातृभाषी अस्ति, ते तेलुगु पठितुं न शक्नुवन्ति. एतादृश गंभीर समस्या अस्ति. एतादृश विसंगतीनां निवारणाय अपि अस्माभिः चिन्तनं करणीयं. यदि संस्कृत पठनं राष्ट्रीय भावैक्यं च वयम् इच्छामः, एतादृश पॉलिसीस् कारणेन एव संस्कृतस्य अद्यपर्यन्तं ह्रासः अभवत्. एतदपि अस्माभिः अवगन्तव्यम्. ब्रिटिश काले या नीतिः अनुसृता सा नीतिः एव इदानीमपि अनुसृयते. तर्हि तदा संस्कृतस्य सैड् लैन् करणीयम् इति संस्कृत शिक्षकाणां वेतनं न्यूनं करणीयं. तदा ब्रिटिश काले यदि गणित विज्ञान इतिहास शिक्षकाणां वेतनं 150 रुपीस् आसीत्, संस्कृत शिक्षक वेतनम् आसीत् 70 रुपीस्. इदानीमपि सा नीतिः प्रचलति. समग्र भारतदेशे 5000 संस्कृत पाठशालासु मध्ये संस्कृत कथमस्ति वेतन श्रेणी? मध्यमा इति 12th स्टैंडर्ड पाठं करोति तस्य वेतनं भवति प्राइमरी स्कूल टीचर वेतनं. शास्त्री आचार्य इति डिग्री पोस्ट ग्रेजुएशन लेवल पाठः भवति, तत्रत्य टीचर्स कृते वेतनं भवति सेकेंडरी स्कूल टीचर वेतनं. समग्र भारतदेशे एतादृशं, परन्तु देशः सहमानः अस्ति, अन्याय्यं तथैव प्रचलति. मध्यप्रदेशे 6th 7th 8th मध्ये संस्कृत पाठः भवति, परन्तु कः संस्कृत पाठं करोति? गणित शिक्षक, विज्ञान शिक्षक, इतिहास शिक्षक संस्कृतं पाठयति. किमर्थम्? अद्यपर्यन्तं संस्कृत टीचिंग पोस्ट एव न दत्तं. परन्तु एतावत् पर्यन्तं वयं संस्कृतेन सह यत् अन्यायं प्रचलति तत् वयं सर्वे मूकप्रेक्षकरूपेण सहमानाः स्मः. अतः संस्कृतस्य एतादृशी दुर्दशा आगता. वयं स्वाभिमानिनः समाजे जनजागरणं कृत्वा यदि संस्कृत भाषा अस्माकं प्रेम्णः भाषा, अभिमानस्य भाषा, अस्माकं पूर्वजानां भाषा, यदि तां भाषां वयम् अद्य इच्छामः तर्हि तस्याः भाषायाः योग्यस्थाने गौरवस्थाने तस्य पुनः प्रतिष्ठापनस्य कार्यमपि अस्माभिः करणीयम्. यदा संस्कृत भाषा भारतस्य व्यवहार भाषा आसीत् तदा भारतं कथमासीत्?
शान्तिपूर्णमासीत् समृद्धमासीत् ज्ञान विज्ञान क्षेत्रे उत्तुंग शिखरं प्राप्नोत् पुनरपि संस्कृत भाषा व्यवहार भाषा करणीया इत्यस्य आशयः पुनः भारतं ज्ञान विज्ञान क्षेत्रे उत्तुंग क्षेत्रं प्राप्नुयात् तादृशस्य नवभारतस्य निर्माणं कर्तुं संस्कृत भाषां वयम् इच्छामः अपि च संस्कृत भाषा पाठनमात्रम् अस्माकम् उद्देशः न संस्कृत भाषायां ये जीवन आदर्शाः उक्ताः संस्कृत वाङ्मये आयुर्वेदे भवतु अन्यान्य शास्त्रेषु भवतु ये जीवन आदर्शाः उक्ताः कीदृशं जीवनं करणीयं किमर्थं जीवनं करणीयं कथं जीवनं करणीयम् इति जीवन तत्त्वं